श्री गणेशाय नमः। श्रीरामाष्टकम्। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं तपोवने विहारिणं
करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं
कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना
नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतातवाक्यकारिणं
तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् वितीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतार्यराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् कृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघूत्तमाष्टकं पठन् निरन्तरं भयं भवोद्भवं न विन्दते।